नमस्कार, स्वागतम अत्र भवताम सर्वेषाम अस्मिन् संस्कृत वार्ता प्रसारणे। अहम अस्मि चंद्रभूषण झा, संप्रति अद्यतन वार्ता। योजना योगेन द्वादश्याः पंचवर्षीय योजनायाः अवधौ प्रगति परिमितिः प्रतिशतम् 8.2% निर्धारिता। एषा परिमितिः पूर्वम् अनुमानितायाः प्रतिशतम् 9% परिमितेः न्यूनतरा वर्तते। द्वादश्याः योजनायाः अभिलेख जातम् अभ्युपगन्तुम् आयोजिते योजनायोगस्य पूर्णाधिवेशने प्रधानमन्त्री डॉक्टर मनमोहन सिंहः अवादीत् यद् वांछिताम् प्रगति परिमितिम् अधिगन्तुम् अर्थव्यवस्थायाम् अस्माभिः निवेशः समेधनीयः। बहुसमवायिक वस्तूनां लघु विक्रये प्रतिशतम् 1.55% यावत् प्रत्यक्षम् वैदेशिकम् निवेशम् समाश्रित्य राजनीतिक दलैः मिश्रिताः प्रतिक्रियाः अभिव्यञ्जिताः। तृणमूल कांग्रेस दलेन प्रशासनाय स्वीयं निर्णयं समीक्षितुं 2 सप्ततिहोरात्मकः अवधिः प्रदत्तः। यूपीए प्रशासनाय समर्थनं प्रददता जनता दल सेक्युलर दलेन समर्थन परावर्तनं तर्जितम्। उत्तर प्रदेश मुख्यमंत्रिणा श्री अखिलेश यादवेन घोषितं यद् उत्तर प्रदेशे अयं निर्णयः नैव क्रियान्वेक्ष्यते। मायावती महोदयया भणितं यद् आगामिनि मासे राष्ट्रीय कार्यकारिण्याः उपवेशने समर्थन प्रवर्तन विषये अन्त्यरूपेण निर्णेष्यते। तैल समवायैः विमानेन्धन मूल्येषु प्रतिशतं प्रायेण 2 मिता वृद्धिः आपादिता। अनेन विमान यात्रायां महार्घतायाः संकेताः अपि लब्धाः। नूतनानि मूल्यानि शनिवासरीय रात्रितः प्रवर्तितानि। जुलाई मासानन्तरं विमानेन्धन मूल्येषु अविच्छिन्नतया 5मेयं वृद्धिर्वर्तते। अन्तः मन्त्रालयीय समूहेन भूयोपि त्रयाणां कृष्णांगार खनिजात प्रखण्डानां आवंटनं निरस्तीकर्तुं निर्णीतमस्ति। गौरांगडीह एबीसी प्रखण्डस्य आवंटनं हिमाचल एमटा पावर लिमिटेड समवायाय, रावणवाड़ा उत्तरीय प्रखण्डस्य च आवंटनं एसकेएस इस्पात एंड पावर लिमिटेड समवायाय विहिते आस्ताम्। इतः पूर्वं सितंबर मासस्य 13 दिवसे अन्तः मन्त्रालयीय समूहेन 4 कृष्णांगार प्रखण्डानां आवंटनं निरस्तीकर्तुं अनुशंसित मासेत। राष्ट्रीय स्वयंसेवक संघस्य पूर्व सरसंघचालकस्य केएस सुदर्शन महोदयस्य अन्त्यसंस्काराः अद्य नागपुर नगरे अनुष्ठास्यन्ते। असौ ह्यः हृदाघातेन रायपुर नगरे दिवंगतः। छत्तीसगढ़ प्रांतस्य रायपुर नगरे गत शताब्दस्य 31 वर्षे तस्य जनहि अभूत्। श्री सुदर्शनः प्रायेण 60 वर्षेभ्यः राष्ट्रीय स्वयंसेवक संघस्य प्रचारकः अवर्तत। अखिल भारतीय प्राच्य विद्या सम्मेलनस्य ऐषमं सत्रं आगामी मासस्य आद्येषु 3 दिवसेषु श्रीनगरे कश्मीर विश्वविद्यालयेन समायोजयिष्यते। सम्मेलनस्य आयोजिका स्थानीय सचिवा तत्रत्य संस्कृत विभागाध्यक्षा प्रोफेसर सत्यभामा राजदान महोदया सूचयति यत् सम्मेलनार्थं सर्वं समुपकल्पितम्। प्रतिभागिनां आवास व्यवस्था विषये अन्तर्जाले कश्मीर विश्वविद्यालयस्य संकेतस्थले सूचनानां प्रथमा सूचिः प्रकाशिता। मंगलवासरं यावत् एतद् विषयिण्यः सर्वाः अपि सूचनाः तत्र उपलप्स्यन्ते इति प्रोफेसर राजदानः संसूचितवती। अखिल भारतीय टेनिस संघेन अस्य शताब्दस्य 14 जून मासं यावत् महेश भूपतिः रोहन बोपन्ना च क्रीडार्थं प्रतिबंधितौ। डेविस चषकीय स्पर्धासु तौ नैव आभ्यन्तरीकरिष्येते। अनुशासनहीनता कारणात् एतौ क्रीडकौ दण्डितौ। टेनिस क्रीडायां डेविस चषकस्य कृते आयोजितासु एशिया ओसियाना रेलिगेशन प्ले ऑफ स्पर्धा मालिकासु भारतेन न्यूजीलैंड देशं विरुद्ध्य 0-0 त्रिभिः अंकैः अग्रेसरत्वम् अधिगतम्। ह्यः भारतस्य दिविज शरण विष्णुवर्धनयोः युग्मः न्यूजीलैंड देशस्य माइकल वेनस डेनियल किंग टर्नर इत्यनयोः युग्मं पराजितवान्। इतः पूर्वं आयोजितयोः एकल स्पर्धयोः अपि भारतेन विजयश्रीः अधिगता आसीत्। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृत वार्ता प्रसारणम् एतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।